शुक्लम् वरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये व्यासम् वसिष्ठ नप्तारम् शक्तेः प्रोत्रमकल्मषम् पराशरात्मजम् वन्दे शुकतातम् तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ओम् नमो विष्णवे प्रभविष्णवे श्रीवैशम्पाय न उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकम् दैवतम् लोके किम् वाप्येकम् परायणम् स्तुवन्तः कङ्कमर्चन्त प्राप्नुयुर्मान वा शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किम् जपन्मुच्यते जन्तुर्जन्म संसार श्रीभीष्म उवाच जगत्प्रभुम् देवदेववनन्तम् पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः स ततोत्थितः समेव नित्यम् भक्त्या पुरुषमव्ययम् ध्यायम् स्तुवम् नमस्यम् च यजमानस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन् नित्यम् भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् स्तवैरच्येन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः यो महद्ब्रह्म परमम्यः परायणम् पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूतानाम् यो व्ययक्रिया यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयम् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पाप यानि नामानि गौण्णानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः तथा देवो भगवान् देवकी सुतः अमृताम् शुद्धवो बीजम् शक्तिर्देवकी तृसामाहृदयम् तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभु विष्णुम् महेश्वरम् अनेकरूप दैत्यान्तम् नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्री भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमतां शुद्भवो भानुरिति बीजम् देवकीनन्दनश्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव, देव परमो की की इति परमो मन्त्रः शङ्खवृन्नन्दकीचक्रीचिकीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामरः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः इति दिग्बन्धः श्री विश्वरूप इति ध्यानम् श्री महाविष्णु प्रीत्यर्थे सहस्र जपे विनियोगः ज्ञानम् क्षीयोर्जनवत् प्रदेशे मौक्तिकानाम् माला क्लुप्ता मौक्ति शुभ्रैरभ्रैरदभ्रैरुपरि आनन्देन पुण्यादरि नरिन ना गदा शङ्ख पाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वीर सुरनिनश्चन्द्र सूर्यौ च नेत्रे कर्णावाशाशिरो द्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थम् यस्य विश्वम् सुरनरखगो भोगि गन्धर्व दैत्यैः चित्रम् रं रम्यते तम् त्रिभुवन वपुषम् विष्णुमीशम् नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारम् भुजल शयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगन सदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमल नयनम् योगि धृध्यान गम्यम् वन्दे विष्णुम् भवभयहरं भयहरम् सर्वलोकैकनाथम् मेघश्यामम् पीत कंशेय वासम् श्रीवत्साङ्कम् कौतुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकाय विष्णुम् वन्दे सर्वलोकैकनाथम् नमः समस्त भूभृते अनेकरूपरूपाय रूपाय विष्णवे प्रभ विष्णवे सशङ्ख चक्रम् स किरीट स पीत वस्त्रम् सरसि सहार नमामि विष्णुम् शिरसा चतुर्भुजम् छायायाम् पारिजातस्य हेम सिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुम् श्रीवत् साङ्कित वक्षसम् रुक्मिणी सत्यभामाभ्याम् सहितम् कृष्णमाश्रये Oh. विश्वम् प्रभुः भूतभव्यभवत्प्रभुः भूतदृग्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानाम् परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् नेत प्रधानपुरुषेश्वरः नारसिंहव पुश्रीमान् केशवः पुरुषोत्तमः सर्वः शर्व शिवस्थानुर्भूतादिर्निधिरव्ययः सम्भवो भवनो भक्ता प्रभव प्रभुरीश्वरः स्वयम्भूष्यम्बुरादित्यः पुष्कराक्षोमः स्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषि पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्पष्टा मनुस्पष्टास्थविष्ठस्थविरोद्ध्रुवः अग्राह्यै शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिक कुब्धाम पवित्रम् मङ्गलम् परम् ईशान प्राणदप्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रम अनुत्तमो दुराधर्षकृतज्ञकृतिरात्मवान् सुरेशः शरणम् शर्म विश्वरेत प्रजा अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः सत्यः समात्मा समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयो निःशुचिश्रमाः अमृतशाश्वतस्थाणुर्वरालोहो महतपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनोजनार्दनः वेदो वेद वेदाङ्गो वेद वित् कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृता कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदादिजः द्विजः अनघो विजयो जेता विश्वयोनिःपुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुश्रीवानमे आत्मा महादृधृत् महेश्वासो मही भर्ता श्रीनिवासः सतङ्गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदम्पतिः मरिचिद्धमनोऽहंसः सुपर्णो भुजगोप्तमः हिरण्यनाभः सुतपाः पद्मनाभ प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षण शास्ता विश्रुतात्मा सुरारिभा गुरुर्गुरुतमोर्धाम सत्यः सत्यपराक्रमः निमिषो निमिष स्रग्ीवाचस्पतिरुदारधीः अग्रणी द्रामणी श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् पात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अधः संवत्तको भङ्गिरनिरोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्व विश्व सत्कर्ता सत्कृतः साधु नरः असङ्ख्येयो विशिष्टः शिष्ट सिद्धार्थः सिद्धसङ्कल्पः सिद्धितः सिद्धिसाधनः वृषा ही वृषभो व्रिशा विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैक रूपो बृहद्रूपश्यिपि विष्टप्रकाशनः प्रतापनः वृद्ध स्पष्टाक्षरो मन्त्रश्चन्द्राम् शुर्भास्कर द्युतिः अमृताम् शुद्भवो भानुः शशबिन्धुः सुरेश्वरः औषधम् जगदः सेतुः सत्यधर्मपराक्रमः भूतभव्य भवन्नाथ पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावत्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नघुषो वृषः क्रोधः क्रोधकृ विश्वबाहुर्महीधरः अच्युत प्रतिथ प्राण प्राणदो वासवानुजः अपाम् निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्द स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुराजिदेवः पुरन्दरः अशोकस्तारणस्तार शूरः शौरिर्जनेश्वरः अनुकूलश्च तावत्त पद्मीपद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृद् महर्धिर्ृद्धो वृद्धात्मा महाक्षोगरुडध्वजः अतुलशरभो भीमः समयज्ञो हविधरिः सर्वलक्षणलक्षण्यो anyway, लक्ष्मीवान्समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवानमिदाशनः उद्भवः क्षोवणो देवः श्रीगर्भः परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परधिपरमस्पष्टस्तुष्ट पुष्टः शुभे क्षणः रामो विरामो विरतो मार्गो नेयोनयोनयः वीरः शक्तिमताम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राणप्राणदप्रणव पृतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोऽक्षजः ऋतु सुदर्शनकाल परमेष्ठीपरिग्रहः उग्रत् संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थ विष्ठो भूर्धर्म यूपो महामखः नक्षत्रनेमिर्नक्षत्रे क्षमः क्षामः समीहनः क्रतुः सत्रम् सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतस् सुमुखः सूक्ष्मस् सुघोषः सुखरस्तु हृदि मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापी नैकात्मा नैक वत्सरो वत्सरो वत्सी रक्तभोधरेश्वरः धर्म कुब्धर्म अभिज्ञाता सहस्रांशुर्विधाताकृतलक्षणः लभस्तिलेमिः सत्तस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्धोक्ता तपिन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः विनयो जयः सत्य सन्धो दाशार्हः सात्वम्पतिः जीवो विनयिता साक्षी मुकुन्दोमिद विक्रमः अम्भो निधिरनन्तात्मा महो धधिशयोऽन्तकः अजो महार्घः स्वाभाव्यो जिरामित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्य धर्मात्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपुरस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृते महावराहो गोविन्दः सुषेणः कनकङ्गनी दुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः मेधा स्वाङ्गो जितकृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् बरहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गति सप्तमः ध्वन्वाखण्ड परशु दारुणो द्रविण प्रदः दिवस्पृक् सर्व दृग्सो वाचस्पति रयो निजः तृसामासाम निर्वाणम् भेषजम् भिषज सन्न्यासकृच्छम निष्ठा शान्तिः परायणम् शुभाङ्गः शान्ति दश्रृष्टा कुवलेशयः गोहितो गोपदे गोप्ता वृषभाक्षो वृष प्रियः अनिवर्ती निवृत्तात्मा सङ्क्षेप्ता क्षेम कृत् शिवः श्रीवत्सवक्षाः श्रीपति श्रीनिवासः श्रीपतिः श्रीमताम्बरः श्रीर श्री श्रीनिवास श्रीनिधिः श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमहाल्लोकत्रयाश्रयः स्वक्षस्वङ्गतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरलीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अच्युष्मानच्चित् कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नोमित विक्रमः काल वीरः शौरिशूर जनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवक् केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म दृग्ब्रह्म ब्रह्म ब्रह्म विवर्धनः ब्रह्म विब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाकमो महाकर्मा महातेजामहोरगः महाकर्तुर्मयज्ञा महा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूनः पूरयिता पुण्यः पुण्यकीर्तिररामयः मनोजवस्तीर्थधरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यद् सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो नलः दत्पहा दत्पदो दृत्वा दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिश्चननः एको नैकः स वक्त्र किम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः वृषभः शून्यो घृता शीरचरश्चरः मानदो मान्यो लोकस्वामी स्वामी सुमेधा मेधजो धन्यः सत्य धरा तेजो तेनो प्रग्रहो निग्रहो व्यग्रो नैक शृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर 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 चतुर्भावश्चतुर्वेद विवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरदिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्गतम् तुस्तम् तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कर्मा महा कृतागमः उद्भवः सुन्दरः सुन्दरो रत्रनाभः सुलोचनः अर्को वाजस शृङ्गी जयन्तः सर्वविद्यी सुवर्णबिन्दु सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुद कुन्द कुन्द पर्जन्यपावनोऽलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रत सिद्धश्चत्रुजिच्छत्रुतापनः निग्रोधो दुम्बरोश्च तश्चाणूरान्ध्रे शूदनः सप्त जि खुः सप्तैधाः सप्तवाहनः अमूर्तिरन् घोचिन्त्यो भय अनुबृहत्कृशस्थूलो गुण महान् अदृत प्राग्वंशो वंश धारभृत्कथितो योगी योगीशः सर्वका आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दायिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः रविर्विरोचनः सूर्यः सवितार विलोचनः अनन्तो हुत भुग्भोक्त्रा सुभदो नैगजोऽग्रजः अनिर्विण्णः सदामर्षी लोकाधिष्ठानमद्भुतः सनात्सनातनतमत्कपिल कपि रव्ययः स्वस्ति दः स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरोद्र कुण्डली चक्री विक्रम यूर्जित शासनः शब्दातिकः शब्दसः शिशिरः शर्वरीकरः अक्रूर पेशलो दक्षो दक्षिणहक्षमिणाम् वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्नशनः वीरहारक्षयः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनाधिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरङ्गदः जननो जन जन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्ध्वज सत्पथाचार प्राणरप्रणवप्रणः प्रमाणम् प्राणनिलय प्राणभृप्राणजीवनः तत्त्वम् तत्र विवेकात्मा भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञे यज्ञ भुव्यज्ञसाधनः यज्ञान्तकृत्यज्ञ गुह्य च आत्मयो निः जातो वैखानः सामदायनः देवगीनन्दन स्रष्टा क्षितिश पापनाशनः शङ्ख बृन्दकी चक्रीशाङ्ग धन्वा तथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधवोन्नमयति परमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इतीदम् कीर्तनीयस्य केशवस्य महात्मनः नाम्नाम् सहस्रम् दिव्यानाम् अशेषेण प्रकीर्तितम् य इदम् श्रृणुयान् नित्यम् यश्चापि परिकीर्तये नाशुभम् प्राप्नुयात् किञ्चित् सोमुत्रैः च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धस्य क्षुद्रत् सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम् भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सद्गतमानसः सहस्रम् वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलम् याति प्राधान्यमेव च अचलाम् श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयम् क्वचिदाप्नोति वीर्यम् तेजश्च विन्द्री भवत्य रोगोद्युगिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगाद्बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नः आपदः दुर्गान्यतितरत्याशु पुरुष पुरुषोत्तमम् सुवन्नाम सहस्रेण नित्यम् भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्वपाप विशुद्धात्मा यातिर्ब्रह्म सनातनम् प्रवासुदेव भक्तानामशुभम् विद्यते क्वचित् जन्म मृत्युजरा व्याधिभयम् नैवोपजायते इवंस्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुख क्षान्तिः श्रीधृति स्मृति न क्रोधो न जमात्सर्यम् न ना लोभो नाशुभा मतिः भवन्ति कृतपुण्यानाम् भक्तानाम् पुरुषोत्तमे द्यौ स दिशो वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वम् स यक्षोरज जगत्पशे जगत्पशेवत्ततेदम् कृष्णस्य स चराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वम् तेजोबलम् धृतिः वासुदेवात्मकान्याहुः क्षेत्रम् क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमम् परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमम् चेदम् जगन्नारायणोद्भवम् योगो ज्ञानम् तथा साङ् विद्या शिल्पादि कर्म च विज्ञानमेतत् सर्वम् जनार्दात् एको विष्णुर्मधद्भूतम् पृथग्भूतान्य नैकषः व्याप्य भूतात्मा व्याप्यभूतात्मा भुङ्क्ते विश्वभुवं व्ययः इमं स्तवम् भगवतो विष्णो व्यासेन कीर्तितम् प्रवेद्य इच्छेत् पुरुष श्रेयत् प्राप्तुम् सुखानि च विश्वेश्वरभजम् देवम् जगत् प्रभुमव्ययम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् न यान्ति पराभवम् उन्नम इति अर्जुनोवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानाम् त्राता भव जनार्दन श्रीभगवानुवाच यो माम् नाम सहस्रेण स्तोतुमिच्छति पाण्डवा सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयोन्नम इति व्यास उवाच वासनाद् भुवनत्रयम् सर्वभूत वासुदेव नमोऽस्तु ते वासुदेव नमोऽस्तुतवोन्नम इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यम् श्रोतुमिच्छाम्यहम् प्रभो ईश्वरो वाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम नाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम नाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम नाम तत्तुल्यं राम नाम वरानने राम नाम वरा नमोन्नम इति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्र मूर्तये सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे कोटियुग धारिणे नमो सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवानी श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मा ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमम् अहम्यहम् परित्राणाय साधूनाम् विलाशाय च धर्म संस्थापनार्थाय सम्भवामि युगे युगे वार्ता विषण्णा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमाना सङ्कीर्त्य नारायण शब्द मात्रम् विमुक्त दुःखाः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणायति समर्पयामि